ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं वर्तते। अहमस्मि जवाहरलालः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सर्वदर्शन विभागे सहायक आचार्य पदे नियुक्तोऽस्मि। वयमद्य बौद्ध दर्शन साहित्यस्य उद्भवः विकासश्च इति विषयम् अधिकृत्य पठामः। तत्र आदौ प्रस्तावना उपस्थाप्यते। वैदिकावैदिक भेदेन भारतीय दर्शनं द्विविधं भवति। सांख्य, योग, न्याय, वैशेषिक, पूर्व मीमांसा, उत्तर मीमांसा भेदेन वैदिक दर्शनानि षट् सन्ति। चार्वाक, जैन, बौद्ध दर्शनानि त्रीणि अवैदिक दर्शनानि सन्ति। अवैदिक दर्शनेषु बौद्ध दर्शनं दर्शनशास्त्रस्य इतिहासे अत्यन्तमेव मौलिकत्वात् विशिष्टं स्थानं विधत्ते। बौद्ध दर्शनम् उपनिषदात्मवादस्य प्रतिफलं वर्तते। अतः अत्र बौद्ध दर्शन विषये विचार्यते। अस्य दर्शनस्य प्रवर्तकः वर्तते भगवान् बुद्धः। बुद्ध प्राक् संहिताकालतः आरभ्य उपनिषद कालं यावत् बहुभिः ऋषिभिः उपदिष्टम् अनुभूतम् अनेककर्तृकं साहित्यम् उपलभ्यते। प्राचीन बौद्ध साहित्ये तु तथा नास्ति। अत्र एकमेव निश्चितं मतम् एकेनैव पुरुषेण स्थापितं प्रवर्तितं च दृश्यते। उपनिषदि आध्यात्मविद्यायाः वैविध्यपूर्णं साश्चर्यम् अध्ययनं वर्तते। बौद्ध साहित्ये विचाराणां स्पष्टाभिव्यक्तिः वर्तते। अतएव प्राचीन बौद्ध सिद्धान्तस्य सफलतायाः कारणं भगवतः बुद्धस्य विशिष्टं व्यक्तित्वमेव वर्तते। बुद्धस्य जन्म ईसा पूर्व 6ठ शताब्दौ कपिलवस्तु नामके ग्रामे स्वीक्रियते। मध्यम निकायस्य अष्टकथायां बुद्धस्य जन्मनः वृत्तान्तं मिलति। अस्य नाम सिद्धार्थः आसीत्। अस्य पितुः नाम शुद्धोदनः, मातुः नाम च मायादेवी आसीत्। जन्मनः पंचमे दिवसे यदा शुद्धोदनः वेदपराङ्गतान् आहूय शिशोः भविष्यम् अपृच्छत् तदा सर्वे एव उक्तवन्तः अयं बालकः चक्रवर्ती भविष्यति, संन्यासग्रहणे सति अयं बुद्धः भविष्यति। तेषु यो हि युवा विद्वान् आसीत् बालकस्य जन्मकाले एव स उक्तवान् अयं तु अवश्यमेव महाज्ञानी महापण्डितः भविष्यति। पुनश्च यत् अयं कमपि वृद्धं, रुग्णं, मृतपुरुषं, भिक्षुं च द्रक्ष्यति तदा संन्यासग्रहणं करिष्यति। जन्मतः सप्तमे दिने एव सिद्धार्थस्य मातुः देहावसानः जातः। ततश्च यशोधरा नामकया कन्यया सिद्धार्थस्य विवाहः जातः। बाल्यकालादेव सिद्धार्थस्य मनसि आत्मनि वा अस्य अनिर्वचनीय संसारस्य रहस्यात्मिका प्रवृत्तिः जिज्ञासां जनयति स्म। सिद्धार्थस्य जीवनस्य चतस्रिभिः घटनाभिः अस्य आत्मपरिवर्तनं जातम्। ताश्च भारेण अवनतः एकः वृद्धमनुष्यः, ज्वरेण तप्तः एकः रुग्णः पुरुषः, मृतशरीरस्य समीपे क्रन्दमानाः जनाः, एकः भिक्षुकश्च। एताभिः संसारस्य दुःखस्वरूपं दृष्ट्वा सिद्धार्थस्य मनसि अत्यन्तमेव पीडा जाता। फलतः भौतिकपदार्थानां निसारतया विक्षिप्तो भूत्वा तन्निवृत्तेः साधनान्वेषणाय राजसुखं परित्यज्य 19तमे वर्षे सिद्धार्थः स्वगृहं
परित्यक्तवान्। इदमेव भगवतः बुद्धस्य महानिष्क्रमणम्। दार्शनिक सिद्धांतेन च आध्यात्मिकोत्कर्षाय प्रयत्नः आरभत। किंचित कालानन्तरं गौतमः पंच सन्यासी मित्रैः सह उरुवेला नामके वने एकांत स्थले जघन्य तपम आत्मानुशासनम् आरभत। तपसा कायः क्षीणः जातः। तपसः निष्फले सति किंचित कालानन्तरं पुनः गया प्रदेशं गत्वा तत्र बोधिवृक्षस्य प्रदक्षिणां विधाय बोधिवृक्षस्य अधः सम्यक् संबुद्धये समाधौ लीनः जातः। तत्रैव बुद्धत्वं प्राप्तं। ततः बुद्धत्व प्राप्त्यानन्तरं सारनाथ नाम के प्रदेशे धर्मचक्रस्य प्रवर्तनस्य प्रथमम् उपदेशं प्रदत्तवान्। तदनन्तरं बहुजन हिताय बहुजन सुखाय भिक्षु संघस्य स्थापनामपि कृतवान्। 40 वर्षं यावत् धर्म प्रचारकस्य जीवनयापनं कृतं। यदा तैः अनुभूतं मम अन्तिमः समयः आगतः तदा स्वशिष्यान् दुःखं दुःखं क्षणिकं क्षणिकं शून्यं शून्यं स्वलक्षणं स्वलक्षणम् इति संसारस्य स्थितिम् अथ च जगतः क्षणिकत्वस्य मोक्षस्य च नित्यत्वस्य उपदेशं दत्वा ईशापूर्व 4ठी शताब्दौ भगवान् बुद्धः महापरिनिर्वाणम् अगच्छत्। भारतभूमौ बौद्ध विचार परंपरायाः प्रारंभः भगवतः बुद्धस्य जन्मतः एव आरभत। ऐतिहासिक गवेषणानुसारेण बौद्ध साहित्यं धार्मिक दार्शनिक रूपेण च परिवर्धितं दृश्यते। धार्मिकं स्वरूपं यत्र आचार मार्गस्य प्रवृत्तिः दृश्यते, दार्शनिकं स्वरूपं च आध्यात्मिक तत्त्वानां सिद्धान्तानां युक्त्या अनुशीलन परम्। अस्याः परंपरायाः हीनयान महायान संप्रदायः धार्मिक दृष्ट्या भगवतः बुद्धस्य सिद्धान्तम् अग्रे सारयति। अन्ये च 4 संप्रदायाः बुद्धस्य दार्शनिकं सिद्धान्तं विवेचयन्ति प्रसारयन्ति च। प्रारंभिक बौद्ध साहित्यं पिटकेषु निहितं वर्तते। पिटकं नाम नैतिक नियमानां पेटिका। यद्यपि पिटकेषु निबद्धं साहित्यं साक्षात् बुद्धस्य एव अस्ति इति नैव वक्तुं शक्यते, तथापि बुद्ध संप्रदायविदाः पिटक साहित्यं बुद्धस्य उपदेशरूपेण एव स्वीक्रियन्ते। सम्प्रति यत् साहित्यम् उपलभ्यते तदेव प्रामाणिकं स्वरूपं वर्तते। तत्र त्रिपिटक साहित्यं परवर्ती परंपरायां भगवतः बुद्धस्य मृत्योरनन्तरं बुद्धानुयायिषु बौद्ध सिद्धांत विषये विवादः जातः। तन्निर्णयाय मगध प्रान्ते राजगृहे एका परिषद् बुद्धस्य प्रथम शिष्यस्य सभापतित्वे आयोजिता। तत्र परिषदि त्रिपिटकेषु निहितानां साहित्यानां वाचनं विविधैः संप्रदायवृद्धैः कृतम्। इयं परंपरा बहुदीर्घकालं यावत् प्रचलिता आसीत्। कालान्तरे एतत् सर्वं लिपिबद्धं ग्रन्थरूपेण त्रिपिटक साहित्यरूपेण जातम्। नैतिक नियमानां दार्शनिक सिद्धान्तानां संग्रहः एव त्रिपिटक साहित्यं वर्तते। तच्च सुत्तपिटकं, विनयपिटकम्, अभिधम्मपिटकं चेति। तत्र सुत्तपिटक साहित्यं सुदीर्घकायं महत्वपूर्णं च वर्तते। अत्र भगवतः तथागतस्य लोकोपकारकोपदेशानां लघुकथानां संग्रहः वर्तते। अत्र भगवतः बुद्धस्य पूर्वजन्मनः कथापि संगृहीता वर्तते। अस्य पंचनिकायाः, दीर्घनिकायः, मध्यमनिकायः, संयुक्तनिकायः, अंगुत्तरनिकायः,
खुद्दकनिकायश्च सन्ति। विनयपिटक साहित्ये भगवतः बुद्धस्य सन्देशः संगृहीतः वर्तते। भिक्षूणाम् अनुशासनस्य, संघनियमानां, व्रतानाम्, आचारशास्त्रस्य च नियमानां संग्रहः अत्र वर्तते। अस्य त्रयः भागाः सन्ति: प्रतिमोक्षः, खंधकः, परिवारः। अभिधम्म पिटक साहित्ये बुद्धोपदिष्टानां दार्शनिक सिद्धान्तानां संग्रहः वर्तते। अस्मिन् विषये एका जनश्रुतिरस्ति यत् भगवान् बुद्धः स्वसिद्धान्तस्य प्रचाराय देवलोकं प्रत्यागच्छत्। तदैव अभिधम्मपिटकस्य पाठ अकरोत्। अत्र 7 दार्शनिकग्रन्थाः सन्ति: धर्मसंगिणी, विभंगः, कथावस्तुः, पुद्गलपर्णत्तिः, यमकः, पट्ठानः नाम प्रस्थानः। प्रस्थानः पाली धर्मशास्त्रं वर्तते, यो हि थेरवाद नामकस्य प्रसिद्ध सिद्धान्तस्य प्रतिपादकः ग्रन्थः वर्तते। बौद्ध परंपरायां त्रिपिटक साहित्यम् अनुश्रुति साहित्यम् उच्यते। अर्थात् यस्य साहित्यस्य प्रवर्तनं श्रवण परंपरया अध्ययन अध्यापनेन जातं तच्च साहित्यम् अनुश्रुति साहित्यम्। अस्मिन् त्रिपिटक साहित्ये 34 ग्रन्थाः संकलिताः सन्ति। तथा ही विनयपिटक साहित्ये 7 ग्रन्थाः, सुत्तपिटक साहित्ये 5 ग्रन्थाः, अभिधम्मपिटक साहित्ये 7 ग्रन्थाः। पिटक साहित्यातिरिक्त अन्यानि अपि पाली साहित्यं वर्तते, येषां बौद्ध साहित्यस्य विकासे महत्वपूर्णम् अवदानं वर्तते। तथा ही मिलिंद प्रश्नः, अष्टकथा, विशुद्धिमार्गः, परमार्थमंजूषा, अभिधर्म संग्रह आदयः प्रमुखाः सन्ति। बौद्ध न्यायदृष्ट्या मिलिंद प्रश्नः अत्यन्तमेव महत्वपूर्णः ग्रन्थः वर्तते। अत्र मिलिंद नागसेनयोः मध्ये यत् प्रश्नोत्तररूपेण वादः जातः तेषामेव अत्र संग्रहः वर्तते। बौद्ध दर्शनस्य 4 संप्रदायाः सन्ति। ते च वैभाषिकः, सौत्रान्तिकः, योगाचारः, माध्यमिकश्चेति। वैभाषिकः अस्य सिद्धान्तस्य प्रवर्तकः वसुबन्धुः वर्तते। अभिधर्मकोशः वसुबन्धुः रचना वर्तते। अस्य संप्रदायस्य सिद्धान्तः वर्तते व्यावहारिक जगति बाह्यपदार्थानाम् अपलापं नैव कर्तुं शक्यते, यतो हि जागतिक पदार्थेषु प्राणिनां जीवनमाश्रितं वर्तते। अतः बाह्य पदार्थानां जागतिक पदार्थानां वा अस्तित्वं तु अस्ति एव इति सर्वास्तित्ववादीनां वैभाषिकानां मतं वर्तते। अस्मिन् मते सर्वेषामेव पदार्थानां ज्ञानं प्रत्यक्षेणैव भवति। धूमं दृष्ट्वा वह्नेः यदनुमानं भवति तत्रापि महानसादौ अनुभूत धूमवह्नि संयोगयोः अनादि संस्कारः मनसि तिष्ठति। येन हि नहि दृष्टः धूमवह्नि संयोगः स धूमं दृष्ट्वा वह्नेः ज्ञानं नैव कर्तुं शक्यते। अतः सर्वेपि पदार्थाः प्रत्यक्षगम्यः एव भवति इति वैभाषिकानाम् आशयः। सौत्रान्तिकाः सूत्रप्रमाणिकाः वयं न तु शास्त्रप्रमाणिकाः। सौत्रान्तिकाः एतेषां सिद्धान्तः वर्तते बाह्यानुमेयः। बाह्यपदार्थाः विनाशशीलाः सन्ति, अतः तेषां प्रत्यक्षं नैव भवितुमर्हति। नैव भवति वा? यथा दर्पणस्य प्रतिबिम्बं दृष्ट्वा बिम्बस्य अनुमानं क्रियते
तथैव बाह्य पदार्थानां सत्यतायाः ज्ञानम् अनुमित्यैव भवितुमर्हति। अतः अस्मिन् मते बाह्य पदार्थाः अपि सत्यम्, आंतरिक चित्तमपि सत्यम्। बाह्य पदार्थानाम् अस्तित्वं नहि स्वीक्रियते चेत् तेषां प्रतीतिरेव न स्यात्। अतः बाह्य पदार्थानाम् अस्तित्वं तु अस्ति एव इति सौत्रान्तिकाः वदन्ति। योगाचारः, योगाचारस्य सिद्धान्तः वर्तते विज्ञानवादः। मैत्रेयनाथः असङ्गनाथश्च विज्ञानवादसिद्धान्तस्य प्रवर्तकाः सन्ति। अस्मिन् मते प्रतिबिम्बेन बिम्बस्य आनुमानिकं ज्ञानं मिथ्या भवति, चित्तमेव एकं मात्रं सत्यं। विज्ञानवादिनां मते बाह्यवस्तूनाम् अस्तित्वमेव नास्ति। परं सत्यस्य ज्ञानं योगाभ्यासेनैव भवितुमर्हति। भवति वा इदं जगत् चित्तरूपमेव। विज्ञानपदवाच्यं चित्तं द्विविधं भवति, आलयविज्ञानं प्रवृत्तिविज्ञानं च। प्रवृत्तिविज्ञानं जगद्रूपं भवति, आलयविज्ञानं चित्तरूपं भवति। तत्र चेतनायाः स्वरूपम् उक्तं वर्तते। चेतनाश्चित्ताभिः संस्कारो मनसश्चेष्टा। यस्यां सत्याम् आलम्बनं प्रति चेतसः प्रस्यन्दवत् भवति, यथा अयस्कान्त वशात् अयः प्रस्यन्दवत् इति विज्ञप्ति मात्रता सिद्धि। योगाचार मते विज्ञान विज्ञेययोः भेदः तु स्पष्टमेव। विज्ञेयं कल्पितत्वात् अवस्तुः, विज्ञानं प्रतीत्य समुत्पन्नत्वात् वस्तुः। आलय विज्ञानं सतत प्रवाहशीलं भवति। तथा ही उक्तम् आलय विज्ञानस्य स्वरूपं तरंगा यद्वत् पवन प्रत्ययेरिताः नृत्यमानाः प्रवर्तन्ते व्युच्छेदश्च न विद्यते। आलयौघस्तथा नित्यं विषय पवने रिताः चित्रैस्तरंग विज्ञानैः नृत्यमानाः प्रवर्तते। चित्तमालय विज्ञानं मनोयन मननात्मकं गृह्णाति विषयान् येन विज्ञानं हि तदुच्यते इति लंकावतार सूत्रे उक्तं वर्तते। माध्यमिकः अस्य सिद्धान्तस्य प्रवर्तकः नागार्जुनः वर्तते। अस्य संप्रदायस्य प्रधानग्रन्थः माध्यमिककारिका सिद्धान्तश्च वर्तते शून्यवादः। अयं सिद्धान्तः सर्ववैनाशिक नाम्नापि अभिहितः वर्तते। अस्मिन् मते शून्यमेव अपरोक्षं पारमार्थिकं तत्त्वं वर्तते। नानात्मकमिदं प्रपञ्चम् अस्य शून्यस्यैव विवर्तः। तथा ही द्वे सत्ये समुपाश्रित्य बुद्धानां धर्मदेशना लोक संवृत्ति सत्यं च परमार्थतः इति माध्यमिककारिकायाम्। अत्र बौद्ध दर्शने शून्य शब्दः सिद्धांत विशेष सूचकः वर्तते। अयं शून्य शब्दः सर्वथा अभाव शून्यः अभावस्य सापेक्षत्वात् शून्यः निरपेक्षः परम तत्वबोधकः आध्यात्मिक मध्यम मार्गस्य उद्भावकत्वात् इदं दर्शनं माध्यमिक उच्यते। तथा ही भावाभावांत द्वैरहितत्वात् सत्स्वभावानुत्पत्ति लक्षणा शून्यता मध्यमा प्रतिपत् मध्यमो मार्ग उच्यते। उक्तम ही अस्तीति नास्तीति उभेपि अन्ता शुद्धि अशुद्धीति इमे पि अन्ता तस्मादुभे अंत विवर्जयित्वा मध्ये स्थानं प्रकरोति पंडितः। बौद्ध दर्शनस्य प्रतिपाद्य विषयेषु चत्वारि आर्य सत्यानि अपि प्रमुखानि सन्ति। अतः अत्र किंचित् विचार्यते। आत्मा परमात्मा जगत् परलोकः पापः पुण्यं मोक्षादि दार्शनिक सिद्धान्तानां विवेचनं बौद्ध दर्शनस्य उद्देश्यं नास्ति। जीवानां दुःखानां अन्तः कथं स्यात् इदमेव उद्देश्यम् आसीत्।
बुद्धत्व प्राप्त्यनन्तरं भगवता बुद्धेन यो हि उपदेशः कृतः तेषु आर्यसत्यानि तानि च आर्यसत्यानि चत्वारि दुःखं दुःखहेतुः दुःखस्य अन्तः दुःखस्य अन्तोपायश्च। दुःखं जीवनं दुःखमयं वर्तते। जन्म मृत्युः शोकः अप्रिय संयोगः प्रिय वियोगः दुःखं वर्तते। एतेषां मूलं वर्तते आसक्तिः। रूप वेदना संज्ञा संस्कार विज्ञान पंचस्कंधाः दुःखानि सन्ति। पृथिव्यादयः महाभूतानि रूपं सुख दुःखानाम् अनुभवः वेदना पूर्व संस्कारजन्य इदं तत् इति भावः संज्ञा रूपादीनां स्मृतिः येन वस्तूनां ज्ञानं भवति सैव संस्कारः चेतनतत्त्वं विज्ञानम् इति। दुःख हेतुः बुद्धस्य प्रतीत समुत्पाद सिद्धान्तः दुःख हेतोः ज्ञानस्य एकमेव उपायः वर्तते। न कोऽपि पदार्थः अहेतुकः भवति। दुःखस्य मुख्यं कारणं तृष्णा वर्तते। तृष्णायाः कारणं पुनः इन्द्रियाणां विषयाः पंचस्कन्धाः सन्ति। अतः इन्द्रियाणां विषयाः पंचस्कन्धाः यदा तृष्णारूपेण भवन्ति तदा ते दुःखं जनयन्ति। बौद्ध दर्शने प्रतिपादितं द्वादश निदानमेव दुःखानां मूलं कारणम्। अतः दुःखस्य निरोधः तृष्णायाः नाशः एव दुःखनाशस्य कारणम्। तृष्णायाः नाशः परित्यागः भवति यदा प्रियवस्तुभ्यः विमोहः स्यात् विषयेभ्यः विरक्तौ स्यात्। विषयेभ्यः विरक्तौ सत्यां भवचक्रस्य द्वादश निदानस्य निरोधः भवति। भवचक्र निरोधात् पुनर्जन्म नैव संभवति। ततश्च शोक मोह तृष्णादीनां नाशे सति दुःख निरोधः भवति। अयं दुःख निरोधः बौद्ध दर्शनस्य सिद्धान्तसारः वर्तते। दुःख निरोधावस्थायां प्राप्य जीवन्नैव निर्वाण प्राप्तिः भवितुमर्हति। दुःख निरोधोपायः यैः कारणैः दुःखानाम् उदयो जायते तेषां दुःख हेतूनां दुःख कारणानां नाशोपायमेव निर्वाण मार्गः उच्यते। अयं च अष्टांगिक मार्गः वर्तते। अनेन अष्टांगिक मार्गेण सर्वे मनुष्याः अभ्युदयं गच्छन्ति। ते च मार्गाः सम्यक् दृष्टिः सम्यक् संकल्पः सम्यक् वाणी सम्यक् कर्म सम्यक् जीविका सम्यक् प्रयत्नः सम्यक् स्मृतिः सम्यक् समाधिः। एते अष्टौ मार्गाः आचार्यैः त्रिषु स्कन्धेषु विभक्ताः। एते स्कन्धाः एव प्रज्ञाशील समाधि नाम्ना त्रिरत्नपदवाच्याः। तत्र बौद्धाचार्याः इत्थं विवेचयन्ति। प्रज्ञा सम्यक् दृष्टिः सम्यक् संकल्पः सम्यक् वाणी शीलं सम्यक् कर्म सम्यक् जीविका सम्यक् प्रयत्नः समाधिः सम्यक् स्मृतिः सम्यक् समाधिः। मनसा वचसा कायसा शुभाशुभ कर्मणां यथार्थ ज्ञानमेव सम्यक् दृष्टिः। यानि चत्वारि आर्य सत्यानि उपदिष्टानि तदनुसारेण दृढ़ इच्छायाः आचरणं संकल्पः। संकल्प विमुक्तस्य यत् फलं वाण्या एव प्रकाशते सा सम्यक् वाणी। हिंसा चौर्य व्यभिचार शून्यं कर्म कर्मान्तमुच्यते। निषिद्ध कर्मणां परित्यागात् अनुष्ठेय कर्मणां आचरणेन जीवकोपार्जनम् आजीविका वर्तते। अशुभ भावानां परित्यागः एव सम्यक् व्यायामश्च सम्यक् प्रयत्नः। शरीर वेदनां मनोवस्थां तदवस्थैव स्मरणं विषयेभ्यः विरक्तेः इयं हेतुः। चित्तस्य एकाग्रतां समाधिरुच्यते। बौद्ध दर्शन साहित्यस्य प्रतीत समुत्पादोपि
महत्वपूर्णः विषयः वर्तते। चत्वारि आर्यसत्यानि प्रतिपादितानि। द्वितीयम् आर्यसत्यम् अस्ति दुःखहेतुः। बौद्धपरम्परायां दुःखस्य एकमेव कारणं नास्ति, अपितु दुःखहेतोः एका सुदीर्घा परम्परा वर्तते। तदस्ति 12 निदानं। जरामरणं, जातिः, भवः, उपादानं, तृष्णा, वेदना, स्पर्शः, षडायतनं, नामरूपं, विज्ञानं, संस्कारः, अविद्या इति। येषु पूर्वं पूर्वं प्रति उत्तरोत्तरं कारणं वर्तते। अतः सर्वेषां दुःखानाम् आदिकारणं वर्तते अविद्या। एतत् 12 निदानम् एव भवचक्रपदवाच्यं वर्तते। तदेव प्रतीत्यसमुत्पादः। अयं च प्रतीत्यसमुत्पादः बौद्धदर्शनस्य मौलिकः सिद्धान्तः वर्तते। अस्य अर्थः वर्तते प्रतीत्य प्राप्तौ सत्यां समुत्पादः अन्यस्य उत्पादः। प्रतीत्यसमुत्पादः बौद्धदर्शनस्य कारणतावादः वर्तते। सांसारिक पदार्थाः परिवर्तमानाः सन्ति। अस्य परिवर्तनस्य व्याख्या कारणतावादेनैव कर्तुं शक्यते। बौद्धदर्शनस्य कार्यकारणनियमः अनित्यः वर्तते। एवं क्रमेण बौद्धदर्शनसाहित्यस्य यो हि विकासक्रमः मया उक्तः, सम्प्रति विषयसंग्रहः उपस्थाप्यते। भारतीयदर्शनेषु बौद्धदर्शनस्य स्थानम् अत्यन्तमेव महत्वपूर्णं वर्तते। अस्मिन् पाठे भगवतः बुद्धस्य इतिवृत्तं, व्यक्तित्वं च प्रतिपादितं वर्तते। ततश्च बौद्धदर्शनस्य विकासः कथं जातः, तत्र के सोपानाः सन्ति इत्यादीनां विषयाणां सविस्तरेण विवेचनं मया कृतं। ततः परं त्रिपिटकसाहित्यस्य स्वरूपं किं, कथं च निर्मिताः सन्ति, बौद्धदर्शनस्य 4 सम्प्रदायाः के सन्ति, के च तेषां 4 सम्प्रदायानां प्रवर्तकाः, तेषां सिद्धान्तानामपि यथामति मया विवेचनम् उपस्थापितं। बौद्धदर्शनस्य 4 आर्यसत्यानि कानि, केन रूपेण प्रतिपादितानि सन्ति इत्यपि मया अत्र उपस्थापितम्। अन्ते पुनः प्रतीत्यसमुत्पादस्य स्वरूपं किम्, एतत् सर्वम् अस्मिन् पाठे मया विचारितं। विश्वसिमि यत् अनेन पाठेन बौद्धदर्शनसाहित्यस्य सामान्यपरिचयः भवतां कृते लाभकरः भविष्यति इति। धन्यवादः। नमस्कारः।